अथ तृतीयोऽध्यायः सूत उवाच जगृहे पौरुषं रूपं भगवान् महदादिभिः संभूतं षोडशकलं आदौ लोकसिसृक्षया यस्याम्भसि शयानस्य योगनिद्रां वितन्वतः नाभिह्रदाम्बुजादासीत् ब्रह्मा विश्वसृजां पतिः यस्यावयवसंस्थानैः कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितं पश्यन्त्यदो रूपं अधब्रचक्षुषा सहस्रपादोरुभुजाननाद्भुतं सहस्रमूर्धश्रवणाक्षिनासिकं सहस्रमौल्यम्बरकुण्डलोल्लसत् एतन्नानावताराणां निधानं बीजमव्ययं यस्यांशांशेन सृज्यन्ते देवतिर्यङ्नरादयः स एव प्रथमं देवः कौमारं सर्गमास्थितः चचार दुश्चरं ब्रह्मा ब्रह्मचर्यम् अखण्डितं द्वितीयं तु भवायास्य रसातलगतां महीम् उद्धरिष्यन्नुपादत्त यज्ञेशः सौकरं वपुः तृतीयं ऋषिसर्गं च देवर्षित्वम् उपेत्य सः तन्त्रं सात्वतमाचष्ट नैष्कर्म्यं कर्मणां यतः तुर्ये धर्मकला सर्गे नरनारायणावृषी भूत्वात्मोपशमोपेतम् अकरोद्दुश्चरं तपः पञ्चमः कपिलो नाम सिद्धेशः कालविप्लुतम् प्रोवाचासुरये साङ्ख्यम् तत्त्वग्रामविनिर्णयम् षष्ठे अत्रेरपत्यत्वम् वृतः प्राप्तो न सूयया आन्वीक्षिकीमलर्काय प्रह्लादादिव्य ऊचिवान् ततः सप्तम आकूत्याम् रुचेर्यज्ञोऽभ्यजायत स यामाद्यैः सुरगणैः अपात् स्वायम्भुवान्तरम् अष्टमे मेरुदेव्यां तु नाभेर्जात उरुक्रमः दर्शयन् वर्त्मधीराणां सर्वाश्रम नमस्कृतम् ऋषिभिर्याचितो भेजे नवमं पार्थिवं वपुः दुग्धे माम् ओषधीर्विप्राः तेनायं सौषत्तमः रूपं स जगृहे मात्स्यं चाक्षुषोधदि संप्लवे नाव्यारोप्य महीमय्याम् अपाद्वैवस्वदं मनुं सुरासुराणाम् उधदिं मत्नतां मन्दराचलं दध्रे कमठरूपेण पृष्टयेकादशे विभुः धान्वन्तरं द्वादशमं त्रयोदशममेव च अपाययत्सुरानन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशं नारसिंहं बिभ्रद्दैत्येन्द्रमूर्जितं ददारकरजैर्वक्षसि एरकां कटकृद्यता पञ्चदशं वामनकं कृत्वागादध्वरं भलेः पदत्रयं याचमानः प्रत्यादित्सुः त्रिविष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिःसप्त कृत्वः कुपितो निःक्षत्राम् अकरोन्महीम् ततः सप्तदशे जातः सत्यवत्याम् पराशरात् चक्रे वेदतरोशाका दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्याण्यतः परम् एकोनविंशे विंशतिमे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवान् अहरद्भरम् ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषाम् बुद्धो नाम्ना जनसुतः कीकटेषु भविष्यति अतासौ युगसन्ध्यायाम् दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्केर्जगत्पतिः
अवतारा हि असंख्येया हरेः सत्त्वनिधेर्द्विजाः यथा विदासिनः कुल्याः सरसस्युः सहस्रशः ऋषयो मनवो देवा मनुपुत्रा महौजसः कलाः सर्वे हरेरेव सप्रजापतयस्तथा एते चांशकलाः पुंसः कृष्णस्तु भगवान् स्वयं इन्द्रारिव्याकुलं लोकं मृडयन्ति युगे युगे जन्मगुह्यं भगवतो य एतत्प्रयतो नरः सायं प्रातर्गृणन् भक्त्या दुःखग्रामाद् विमुच्यते एतद्रूपं भगवतो ह्यरूपस्य चिदात्मनः मायागुणैः विरचितं महदाधिभिरात्मनि यथा नभसि मे गौघो रेणुर्वा पार्थिवोऽनिले एवं द्रष्टरि दृश्यत्वम् आरोपितम् अबुद्धिभिः अतः परं यदव्यक्तम् अव्यूढगुणव्यूहितम् अदृष्टाश्रुतवस्तुत्वात् स जीवो यत्पुनर्भवः यत्रेमे सदसद्रूपे प्रतिषिद्धे स्वसंविदा अविद्यया आत्मनि कृते इति तद्ब्रह्मदर्शनम् यद्येषो परता देवी माया वैशारदीमतिः सम्पन्न एवेति विदुः महिम्नि स्वे महीयते एवं जन्मानि कर्माणि ह्यकर्तुः अजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पतेः स वा इदं विश्वम् अमोघलीलः सृजत्यवत्यत्ति न सज्जतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षाड्वर्गिकं जिघ्रति षड्गुणेशः न चास्य कश्चित् निपुणेन धातुः अवैति जन्तुः कुमनीशमूतिः नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटचर्या विवाग्यः स वेदधातुः पदवीं परस्य दुरन्तवीर्यस्य रथाङ्कपाणेः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम् अतेह धन्या भगवन्त इत्तम् यद्वासुदेवे अखिललोकनाते कुर्वन्ति सर्वात्मकम् आत्मभावम् न यत्र भूयः परिवर्त उग्रः इदं भागवतं नाम पुराणम्।